समस्तलोकान् समस्तलोलगुरुशिवसदुर्भय सर्वसिद्धिप्रदात्री तस्मादनिश्च पूज्यमभयदाभ्या कामधेनविनमुखो शिरसि ब्रह्मणे नमः स्पन्दरुचिराय नमः। मन्त्रपुष्पं समर्पयामि। मस्तकनन्दिकेश्वराय नमः। मन्त्रपुष्पं समर्पयामि। मन्त्रपुष्पं समर्पयामि। चतुर्वेदेभ्यो नमः। मन्त्रपुष्पं समर्पयामि। ऋषि वरुणाय नमः। मन्त्रपुष्पं समर्पयामि। किङ्कराय नमः। मन्त्रपुष्पं समर्पयामि। कामधेनविसर्गफणिगन्धपुष्पं समर्पयामि। नमस्कारं गुरुविदमृतं नैवेद्यं स्वाहा। धर्मरतपुत्रमसि स्वाहा। पञ्चप्राणमुद्रं दर्शयित्वा हस्ते पुष्पाञ्जलिं गृहीत्वा। भगवसमनास्ति कथं पृथिव्यां वहन्ति दर्शन्ति गहन्ति पापो। निर्वाणभारामृतं सेवन्ति रुद्राय दद्याकुलं मध्यन्ते। ज्ञानत्वे सर्वभूतेषु जाजद्भि ॐ कदाचित् ततविविध मृताभिर्नारी वदन कमलास्वादमभि।